श्रीगुरुभ्यो नमः। स्वागतं सर्वेभ्यः। एतावत्पर्यन्तम् अस्माभिः वाच्यार्थे विधिरूपे प्रतीयमानः प्रतिषेधरूपः, पुनः वाच्यार्थे प्रतिषेधरूपे प्रतीयमानः विधिरूपः, वाच्यार्थे विधिरूपे प्रतीयमानः अनुभयरूपः, पुनः वाच्यार्थे प्रतिषेधरूपे प्रतीयमानः अनुभयरूपः, वाच्यादेः प्रतीयमानार्थस्य विषयः भिन्नरूपः इत्येवं रीत्या अस्माभिः वाच्यप्रतीयमानयोः भेदः ज्ञातः। इदानीम् एनं विषयं ध्वन्यालोके आनन्दवर्धनाचार्यः उपसंहरति। तत् कथमिति इदानीं पश्यामः। अन्ये च एवं प्रकाराः वाच्याद् विभेदिनः प्रतीयमानभेदाः सम्भवन्ति, तेषां दिङ्मात्रमेतत् प्रदर्शितम्। अन्ये च एवं प्रकाराः, केवलम् एतद् यद् पञ्चविधः अस्माभिः प्रदर्शितः केवलम् एवं रीत्या एव वाच्यप्रतीयमानयोः भेदः सम्भवति, अन्यरीत्या तु न सम्भवति इति न चिन्तनीयम्। एवं प्रकाराः वाच्याद् विभेदिनः प्रतीयमानभेदाः बहवः सम्भवन्ति। इतोपि केवलं दिङ्मात्रमत्र प्रदर्शितम् इति वदन्नस्ति। अनया दिशा अग्रेपि अस्माभिः तयोः भेदाः ज्ञातुं शक्यन्ते। एते सर्वेपि कस्य ध्वनेः उदाहरणत्वेन प्रदर्शितम् इत्युक्ते वस्तुध्वनेः। वाच्यं वस्तु, पुनः प्रतीयमानमपि वस्तु, वाच्यवस्तुनः प्रतीयमानवस्तुनः भेदः, पुनः अलङ्काराणामपि तथा सम्भवति, रसस्यापि सम्भवति। एतावन्ति उदाहरणानि केवलं वस्तुनः एव दर्शितानि इति वदन्नस्ति। अतः अग्रे वदति, द्वितीयोऽपि प्रभेदः वाच्याद् विभिन्नः सप्रपञ्चम् अग्रे दर्शयिष्यते। एवं वाच्याद् विभेदिनः प्रतीयमानस्य अन्येपि ये भेदाः सम्भवन्ति, तत्र द्वितीयः नाम अलङ्कारध्वनिरूपः। यतोहि ध्वनौ तु वस्तुध्वनिः, अलङ्कारध्वनिः, रसध्वनिः इति अस्ति खलु, त्रयः प्रकाराः। तेन वस्तुध्वनेः इदानीं प्रदर्शितं पञ्चप्रकाराः दिङ्मात्रमत्र प्रदर्शिताः। इदानीं द्वितीयः अलङ्कारध्वनिः। अलङ्कारध्वनिरूपः भेदोऽपि वाच्यालङ्कारात् भिन्नः भवति। वाच्यालङ्कारात् प्रतीयमानालङ्कारः भिन्नः। अयं विषयस्तु अग्रे सविस्तरं प्रतिपाद्यते। अग्रे नाम द्वितीयोद्योते विवक्षितान्यपरवाच्यस्य द्वितीयभेदप्रभेदवर्णनावसरे तत् प्रदर्शयिष्यते। अर्थात् यथा वस्तुध्वनिः विधिनिषेध तदुभयात्मनारूपेण सङ्कलय्य प्रदर्शितः, तथा अलङ्कारध्वनेः प्रदर्शनं कर्तुं न शक्यते अत्र। यतोहि अलङ्काराणां भूयस्त्वात्। अलङ्काराः तु बहुविधः भवति। अत एव अलङ्काराणां तथा भेदप्रभेदः न दर्श्यते अत्र। अग्रे द्वितीय उद्योते तद्विषये उक्तमस्ति। पुनः तृतीयः नाम रसध्वनिः। मूले एवमस्ति ध्वन्यालोके, तृतीयस्तु रसादिलक्षणः प्रभेदः वाच्यसामर्थ्याक्षिप्तः प्रकाशते, न तु साक्षात् शब्दव्यापारविषयः इति वाच्याद् विभिन्न एव। रसध्वनिस्तु भेदः स्वयं सिद्ध्यति। वस्त्वलङ्काररसेषु त्रिविधेषु ध्वनिभेदेषु रसध्वनिः इति तृतीयः भेदः। सः रसादिलक्षणः। रसादिलक्षणः, रसादिः नाम रस, भाव, तदाभास, भावोदय, भावसन्धि, पुनः भाव प्रशम, भावशबलता, एवम् अष्टौ
रस भाव रसाभास भावाभास भावोदय भावसंधि भावशान्तिः पुनः भावशबलता एते 8 प्रकाराः रसादिः इति उच्यन्ते। एतदेव रसादिः एव लक्षणं स्वरूपं यस्य नाम कस्य रसध्वनेः। तेन रसभाव तदाभासादयः लक्षणं स्वरूपं यस्य सः रसध्वनिः इत्यर्थः। वाच्यसामर्थ्याक्षिप्तः वाच्यस्य सामर्थ्येन आक्षिप्तः सन् प्रकाशते। अर्थात् शब्दस्य ध्वननव्यापारः। अयं व्यापारः अर्थसहकृतस्य शब्दस्य। साक्षात् शब्दव्यापारविषयः साक्षात् शब्दव्यापारः अभिधा तस्य विषयः न इत्यर्थः। स्वशब्दनिवेदितत्वेन शृङ्गारादिना शब्देन अभिधा व्यापारवशादेव निवेदितत्वेन। ग्रन्थकारः आनन्दवर्धनः वाच्यार्थात् त्रिविधस्यापि ध्वनेः पार्थक्यं दर्शयितुं प्रयत्नशीलः वर्तते। इदानीं यावत् वाच्याद् वस्तुध्वनेः भेदं 5 उदाहरणैः प्रादर्शयत्। साहित्यदर्पणे वाच्यात् वस्तुध्वनेः विभेदकानि अन्यान्यपि तत्त्वानि सन्ति। येषां समेषां संकलय एवं कारिकामुखेन उपस्थापयति तत्र साहित्यदर्पणे। बोद्धृस्वरूपसंख्या निमित्त कार्यप्रतीतिकालानाम् आश्रयविषयादीनां भेदाद् भिन्नो अभिधेयतो व्यङ्ग्यः इति। ध्वनेः द्वितीयः भेदः अलङ्कारध्वनिरस्ति इति भवन्तः जानन्ति। अयं ध्वनिरपि वाच्याद् विभिन्नः वर्तते। विस्तारेण सह अस्य पार्थक्यं द्वितीयोद्योते विवेचयिष्यते। यतोहि अलङ्कारध्वनेः विषयः विस्तृतः अस्ति। ध्वनेः तृतीयः भेदः रसः। अस्य रसस्य वाच्यात् पार्थक्यं साधयितुम् अन्वयव्यतिरेकव्याप्त्योः साहाय्यम् आदधाति ग्रन्थकारः। ग्रन्थकारस्य वाच्याद् रसस्य विभेदिका सरणिः अन्वयव्यतिरेकव्याप्तिरूपा वर्तते। अतः रससम्बन्धी चर्चायाः प्राक् अन्वयव्याप्तेः व्यतिरेकव्याप्तेश्च स्वरूपं किमिति अवश्यम् अवगन्तव्यम्। तत्सत्त्वे तत्सत्त्वम् इति अन्वयसहचारः। यस्य कस्यचित् वस्तुविशेषस्य विद्यमानतायामेव कस्यचित् वस्तुविशेषस्य विद्यमानता भवति। तयोः द्वयोः वस्तुनोः अयं साहचर्यसम्बन्धः अन्वयव्याप्त्या भवति। वह्निः सत्त्वे धूमसत्त्वम् इत्येतत् अस्य उदाहरणं भवति। वह्निः अस्ति चेदेव तस्मात् धूमः निस्सरति। अत एव वह्निः सत्त्वे धूमसत्त्वम् इति अन्वयव्याप्तिः इति उच्यते। पुनः तदभावे तदभावः इति व्यतिरेकः। कस्यचिद् वस्तुविशेषस्य अभावे सति कस्यचिद् वस्तुविशेषस्य अभावः ज्ञायते तत्र व्यतिरेकव्याप्तिर्भवति। आभ्याम् अन्वयव्यतिरेकाभ्यामेव द्वयोः वस्तुनोः परस्परं सम्बन्धस्य बोधः जायते। वह्न्यभावे धूमाभावः इत्येतत् व्यतिरेकव्याप्तेः उदाहरणं भवति। वह्निर्नास्ति चेत् कथं धूमः भवति? न। तेन वह्निर्नास्ति चेत् धूमोऽपि नास्ति। तेन वह्निसत्त्वे धूमसत्त्वमिति अन्वयव्याप्तिः, वह्न्यभावे धूमाभावः इति व्यतिरेकव्याप्तिः। एवम् अन्वयव्यतिरेकाभ्यामेव द्वयोः वस्तुनोः परस्परसम्बन्धस्य ज्ञानं जायते। आनन्दवर्धनमम्मटाचार्यादीनाम् इयमेव सरणिः सर्वेषां विषयाणां तत्त्वानां वा निर्धारणे आधारभूता वर्तते। रसः वाच्यार्थः व्यङ्ग्यार्थो वा अस्ति इति बोधयितुम्
अन्वयव्यतिरेकौ आश्रित्य आनन्दवर्धनः व्याख्याति। रसः न साक्षात् शब्दव्यापारविषयः। यथा वाच्यः अभिधयावृत्त्या वाचकात् शब्दात् साक्षात् संकेतितार्थः वर्तते, तथैव रसः वाच्यः नास्ति। असौ शब्दव्यापारस्य नाम वाचकशब्दस्य अभिधाव्यापारस्य विषयः नास्ति, अपि तु वाच्यसामर्थ्येन आक्षिप्तः सन् प्रतीयते। अतः वाच्याद् विभिन्न एव। रसस्य वाच्यत्वम् उभयता स्यात्, स्वशब्दनिवेदितत्वेन विभावादिप्रतिपादनमुखेन वा। एनं विचारं वयम् अग्रिमपाठे पश्यामः।